तमहं भ्रातरं दृष्ट्वा सूर्यरश्मिभिरर्दितं पक्षाभ्यां छादयामास स्नेहात् परमविह्वलम्। पदच्छेदः। तमहं तम् अधिकम् अहं सूर्यरश्मिभिरर्दितं सूर्यरश्मिभिः अधिकम् अर्दितं। विग्रहः। परमविह्वलं। परमं यथा स्यात् तथा विह्वलः तम्। अन्वयः। अर्थः। सूर्यरश्मिभिः सूर्यकिरणैः अर्दितं पीडितं परमविह्वलं स्वाङ्गधारणे नितराम् अशक्यं। भ्रातरं सोदरं दृष्ट्वा वीक्ष्य अहं सम्पातिः। स्नेहात् प्रेम्णा पक्षाभ्यां स्वपत्राभ्यां तं जटायुषं छादयामास छादनमकरवम्। सारांशः। सूर्यस्य निशितैः किरणैः पीडितं भयेन नितरां व्याकुलं तं सोदरं दृष्ट्वा अहं प्रेम्णा पक्षौ प्रसार्य आच्छादितवान्।